ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झ्रौं झ्रौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झ्रौं झ्रौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झ्रौं झ्रौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झ्रौं झ्रौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झ्रौं झ्रौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झ्रौं झ्रौं नमः स्वाहा। ॐ
ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु गुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु गुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु गुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु गुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु गुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः
पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः
श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु गुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु गुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु गुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु गुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु गुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु गुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले
किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। ॐ ह्रीं अर्हं नमोच्चारणानं झौं झौं नमः स्वाहा। ॐ श्रां श्रीं श्रूं श्रः शत्रुभयनिवारणाय ठ ठ नमः स्वाहा। ॐ नमो भगवते पुत्रार्थसौख्यं कुरु कुरु ह्रीं नमः स्वाहा।